द्वितीयोऽध्यायः विनियोगः मध्यम चरित्रस्य विष्णुर्षिः महालक्ष्मीर्देवता उष्णिक्षन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यम चरित्रजपे विनियोगः ध्यानम् ओम अक्षश्रकपरशुं गदेशकुलिशं पद्मं धनुष्कुंडिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतीं हस्तै प्रसन्नाननां सेवै सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमुद्युद्धं पूर्णमब्दशतं पुरा महिषेसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिद्रो भुन्महिषासुराः ततः पराजिता देवः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेक्ष गरुडध्वजौ यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशा कथयामाशुर्देवा विभवविस्तरं सूरेन्द्राग्निनीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठते स्वर्गान्युराकृतः सर्वे तेन देवगणा भुवि विचरन्ति यथा वृत्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वमरारिविचेष्टितं शरणं वा प्रपन्नात्म वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनाः चकारः कोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैकं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं तुषा यद्भुच्छाम्भवं तेजस्तेनाज्जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चेन्द्रेण चाभवत् वारुणेन च जङ्गूरुनितम्बस्तेजसा भुवाः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां चकराङ्गुल्याः कौवेरेण च नासिका तस्यास्तु दन्तः सम्भूता प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा तथा समस्तदेवानां तेजो राशिसमुद्भवाम् तां विलोक्यमुदं प्रापुरमरामैषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्य पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रताः शङ्खं च वरुणं शक्तिं ददौ तस्यै हुताशनाः मारुतो दत्तवांश्चापं बाणपूर्णे तथे सुधि वज्रमिन्द्रसमुत्पाद्य कुलिशादमराधिपाः ददौ तस्य सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चाम्पतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणि तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम्
अंगुलीयकरत्नानि समस्तास्वंगुलेषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा विद्यं च दंशनम् अम्लान पंकजां मालां शिरस्यूरसि चापराम् अदद्दज्जलधिस्तस्यै पंकजं चाति शोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानितान्नाद्वोचैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभूषकला लोका समुद्राश्च च कम्पिरे चचालवसुधाचेलु सकलाश्च महीधरा जयति देवाश्च मुदा तामूचुः सिंहवाहिनीं तुष्टुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सनद्धा किल सैन्यास्ते समुतस्थूरुदायुधाः आह किमेतदिति क्रोधाद्भावास्यमहिषासुराः अव्यधावत तं शब्दमशेषैरसुरैर्वृताः सददर्श ततो देवीं व्याप्तलोकत्रयां तुषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बराम् शोभिताशेषपातालां धनुर्ज्यानीश्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृत्ते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपीतदिगन्तरम् महिषासुरसेनानिश्चिक्षुराख्यो महासुराः युधे चामरश्चान्यश्चतुरङ्गबलान्विताः रथानामयुते षड्विरुदग्राख्यो महाशुराः अयुध्यतायुतानां च सहस्रेण महाहनूः पञ्चाशद्विश्च न्यूतैरसिलोमा महासुराः अयुतानां शतैः षड्भिर्वास्कलो युधे रणे गजवाजिसहस्रोघैरनेकैः परिवारिताः वृत्तो रथानां कोट्या च युद्धे तस्मिन् युध्यत विडालाख्यो युतानां च पञ्चाशद्विरथायुतैः युधे संयुगे तत्र रथानां परिवारिताः अन्ये च तत्रायुतशो रथनागहैर्वृता युधु संयुगे देव्या स तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुराः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युधु संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानाशुरर्षिवेः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि च इषेश्वरी सोऽपि क्रुद्धो दुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वने स्विवौताशनाः निःश्वासान्मुचे याश्च युध्यमानारणेऽम्बिका त एव सद्य सम्भूता गणाशतसहस्रशा युधुस्ते परशुभिर्विन्दिपालाशिपट्टिशैः नाशयन्त्वसुरगणान् देवीशक्त्युपबृंहिता अवादयन्तपटहान् गणः शङ्कास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वाचान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुविषेरते
वेमुश्च केचिद् रुधिरं मुशलेन वृषं हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तराश्च रोघेण कृता केचिद्रणाजिरे श्येनानुकारिणः प्राणान्मूचुस्त्रिदशार्दनाः केषाञ्चिद्भावश्चिन्नाच्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकभावक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतितः पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीता परमायुधाः नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्नशिरसा खड्गशक्तृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागास्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणाः शोणितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वाराणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्यक्षयं यथावन्निस्तृणदारू महाचयं स च सिंहो महानादं त्रिजन्दुतकेशराः शरीरे व्योमरारीणामशुनिव विचिन्वते देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवे ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरसैन्यसंहारनाम द्वितीयोपारायणः।